जटाटवीगलज्जलप्रवाहपावितस्थले गलेवलं व्यलम्बिताम्बुजङ्गतुङ्गमालिकां डमड्ढमड्ढमड्ढमन्निनादवड्डमर्वयं चकारचण्डताण्डवं तनोतु न शिवं शिवम् ॐ नमः शिवाय ॐ नमः शिवाय धरान्द्रेन्द्रनन्दिनी विलासबन्धुबन्धुर सुरद्दिगन्ति सन्तति प्रमोदमान मनसे कृपाकटाक्षधोरणि निरुद्धरुद्धरापति पतिञ्चिगम्बरि मनोविनोदमेधु वस्तुनि ॐ नमः शिवाय ॐ महाप्राणदीपं शिवं शिवं महङ्काररूपं शिवं शिवं महसूर्यचन्द्राग्निनेत्रं पवित्रं महदाडतिमिरात्कं सौरगात्रं महकान्तिबीजं महदिव्यतेजं भवनीसमेतं भजे मञ्जुनादम् नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवकराय च धनधराय च महाप्राणदीपं शिवं शिवं महङ्काररूपं शिवं शिवं ढं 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 ढङ्कानिनादनवताण्डवाडम्बरं तद्धिम्मितकधिम्मिधिम्मिधिमिधिम्मि सङ्गीतसाहित्यसुमकमलबम्बरम् ओङ्कार भिङ्कार ओङ्कार ओङ्कार जनादेश्वरं ब्रह्मनादेश्वरं ऋग्वेदमाद्यं यजुर्वेदवेद्यं सामप्रगीतम् अदर्वप्रभातम् सौराष्ट्रसुन्दरं शोभनादेश्वरं श्रीशैलमन्दिरं श्रीमल्लिकार्जुनम् उज्जयिनीपुरमहाकालेश्वरं वैद्यनाथेश्वरं महाभीमेश्वरं अमरलिङ्गेश्वरं काशीविश्वेश्वरं परं विश्वेश्वरं ब्रह्मनादेश्वरं श्रीकेदारलिङ्गेश्वरम् अग्निलिङ्गात्मकं ज्योतिलिङ्गात्मकम् आत्मलिङ्गात्मकम् अखिललिङ्गात्मकम् अग्निसोमात्मकम् अनादिम् अमेदिम् अगमम् अहित्यम् अमोघम् अखण्डम् अनन्तम् धर्मस्थलक्षेत्रपरपरं ज्योतिम्